श्री जानकी स्तोत्रम। सर्वजीवशरण्ये श्री सीते वात्सल्य सागरे मातृमैथिली सौलभ्ये रक्ष मां शरणागतं। कोटिकन्दर्पलावण्यां सौन्दर्यैकस्वरूपिणीं सर्वमङ्गलमाङ्गल्यां भूमिजां शरणं व्रजे। शरणागतदीनार्त परित्राणपरायणां सर्वस्यार्तिहरां राम व्रतां त्वां शरणं व्रजे। सीतां विदेहतनयां रामस्य दयितां शुभां हनुमतां समाश्वस्तां भूमिजां शरणं व्रजे। अस्मिन् कलिमलाकीर्णे काले घोरभवार्णवे प्रपन्नानां गतिर्नास्ति श्रीमद्रामप्रियां विना। सर्वजीवशरण्ये श्री सीते वात्सल्यसागरे मातृमैथिली सौलभ्ये रक्ष मां शरणागतं। कोटिकन्दर्पलावण्यां सौन्दर्यैकस्वरूपिणीं सर्वमङ्गलमाङ्गल्यां भूमिजां शरणं व्रजे। शरणागतदीनार्त परित्राणपरायणां सर्वस्यार्तिहरां राम व्रतां त्वां शरणं व्रजे। सीतां विदेहतनयां रामस्य दयितां शुभां हनुमतां समाश्वस्तां भूमिजां शरणं व्रजे। अस्मिन् कलिमलाकीर्णे काले घोरभवार्णवे प्रपन्नानां गतिर्नास्ति श्रीमद्रामप्रियां विना। सर्वजीवशरण्ये श्री सीते वात्सल्यसागरे मातृमैथिली सौलभ्ये रक्ष मां शरणागतं। कोटिकन्दर्पलावण्यां सौन्दर्यैकस्वरूपिणीं सर्वमङ्गलमाङ्गल्यां भूमिजां शरणं व्रजे। शरणागतदीनार्त परित्राणपरायणां सर्वस्यार्तिहरां राम व्रतां त्वां शरणं व्रजे। सीतां विदेहतनयां रामस्य दयितां शुभां हनुमतां समाश्वस्तां भूमिजां शरणं व्रजे। अस्मिन् कलिमलाकीर्णे काले घोरभवार्णवे प्रपन्नानां गतिर्नास्ति श्रीमद्रामप्रियां विना। सर्वजीवशरण्ये श्री सीते वात्सल्यसागरे मातृमैथिली सौलभ्ये रक्ष मां शरणागतं। कोटिकन्दर्पलावण्यां सौन्दर्यैकस्वरूपिणीं सर्वमङ्गलमाङ्गल्यां भूमिजां शरणं व्रजे। शरणागतदीनार्त परित्राणपरायणां सर्वस्यार्तिहरां राम व्रतां त्वां शरणं व्रजे। सीतां विदेहतनयां रामस्य दयितां शुभां हनुमतां समाश्वस्तां भूमिजां शरणं व्रजे। अस्मिन् कलिमलाकीर्णे काले घोरभवार्णवे प्रपन्नानां गतिर्नास्ति श्रीमद्रामप्रियां विना। सर्वजीवशरण्ये श्री सीते वात्सल्यसागरे
मातृमैथिलीसौलभ्ये रक्ष मां शरणागतं कोटिकन्दर्पलावण्यां सौन्दर्यैकस्वरूपिणीं सर्वमङ्गलमाङ्गल्यां भूमिजां शरणं व्रजे शरणागतदीनार्त परित्राणपरायणां सर्वस्यार्तिहरां राम व्रतां त्वां शरणं व्रजे सीतां विदेहतनयां रामस्य दयितां शुभां हनुमतां समाश्वस्तां भूमिजां शरणं व्रजे अस्मिन् कलिमलाकीर्णे काले घोरभवार्णवे प्रपन्नानां गतिर्नास्ति श्रीमद्रामप्रियां विना सर्वजीवशरण्ये श्री सीते वात्सल्यसागरे मातृमैथिलीसौलभ्ये रक्ष मां शरणागतं कोटिकन्दर्पलावण्यां सौन्दर्यैकस्वरूपिणीं सर्वमङ्गलमाङ्गल्यां भूमिजां शरणं व्रजे शरणागतदीनार्त परित्राणपरायणां सर्वस्यार्तिहरां राम व्रतां त्वां शरणं व्रजे सीतां विदेहतनयां रामस्य दयितां शुभां हनुमतां समाश्वस्तां भूमिजां शरणं व्रजे अस्मिन् कलिमलाकीर्णे काले घोरभवार्णवे प्रपन्नानां गतिर्नास्ति श्रीमद्रामप्रियां विना सर्वजीवशरण्ये श्री सीते वात्सल्यसागरे मातृमैथिलीसौलभ्ये रक्ष मां शरणागतं कोटिकन्दर्पलावण्यां सौन्दर्यैकस्वरूपिणीं सर्वमङ्गलमाङ्गल्यां भूमिजां शरणं व्रजे शरणागतदीनार्त परित्राणपरायणां सर्वस्यार्तिहरां राम व्रतां त्वां शरणं व्रजे सीतां विदेहतनयां रामस्य दयितां शुभां हनुमतां समाश्वस्तां भूमिजां शरणं व्रजे अस्मिन् कलिमलाकीर्णे काले घोरभवार्णवे प्रपन्नानां गतिर्नास्ति श्रीमद्रामप्रियां विना सर्वजीवशरण्ये श्री सीते वात्सल्यसागरे मातृमैथिलीसौलभ्ये रक्ष मां शरणागतं कोटिकन्दर्पलावण्यां सौन्दर्यैकस्वरूपिणीं सर्वमङ्गलमाङ्गल्यां भूमिजां शरणं व्रजे शरणागतदीनार्त परित्राणपरायणां सर्वस्यार्तिहरां राम व्रतां त्वां शरणं व्रजे सीतां विदेहतनयां रामस्य दयितां शुभां हनुमतां समाश्वस्तां भूमिजां शरणं व्रजे अस्मिन् कलिमलाकीर्णे काले घोरभवार्णवे प्रपन्नानां गतिर्नास्ति श्रीमद्रामप्रियां विना सर्वजीवशरण्ये श्री सीते वात्सल्यसागरे मातृमैथिलीसौलभ्ये रक्ष मां शरणागतं कोटिकन्दर्पलावण्यां
सौन्दर्यैकस्वरूपिणीं सर्वमङ्गलमाङ्गल्यां भूमिजां शरणं व्रजे। शरणागतदीनार्त परित्राणपरायणां सर्वस्यार्तिहरां राम व्रतां त्वां शरणं व्रजे। सीतां विदेहतनयां रामस्य दयितां शुभां हनुमतां समाश्वस्तां भूमिजां शरणं व्रजे। अस्मिन् कलिमलाकीर्णे काले घोरभवार्णवे प्रपन्नानां गतिर्नास्ति श्रीमद्रामप्रियां विना। सर्वजीवशरण्ये श्री सीते वात्सल्यसागरे मातृमैथिलीसौलभ्ये रक्ष मां शरणागतं। कोटिकन्दर्पलावण्यां सौन्दर्यैकस्वरूपिणीं सर्वमङ्गलमाङ्गल्यां भूमिजां शरणं व्रजे। शरणागतदीनार्त परित्राणपरायणां सर्वस्यार्तिहरां राम व्रतां त्वां शरणं व्रजे। सीतां विदेहतनयां रामस्य दयितां शुभां हनुमतां समाश्वस्तां भूमिजां शरणं व्रजे। अस्मिन् कलिमलाकीर्णे काले घोरभवार्णवे प्रपन्नानां गतिर्नास्ति श्रीमद्रामप्रियां विना। सर्वजीवशरण्ये श्री सीते वात्सल्यसागरे मातृमैथिलीसौलभ्ये रक्ष मां शरणागतं। कोटिकन्दर्पलावण्यां सौन्दर्यैकस्वरूपिणीं सर्वमङ्गलमाङ्गल्यां भूमिजां शरणं व्रजे। शरणागतदीनार्त परित्राणपरायणां सर्वस्यार्तिहरां राम व्रतां त्वां शरणं व्रजे। सीतां विदेहतनयां रामस्य दयितां शुभां हनुमतां समाश्वस्तां भूमिजां शरणं व्रजे। अस्मिन् कलिमलाकीर्णे काले घोरभवार्णवे प्रपन्नानां गतिर्नास्ति श्रीमद्रामप्रियां विना। सर्वजीवशरण्ये श्री सीते वात्सल्यसागरे मातृमैथिलीसौलभ्ये रक्ष मां शरणागतं। कोटिकन्दर्पलावण्यां सौन्दर्यैकस्वरूपिणीं सर्वमङ्गलमाङ्गल्यां भूमिजां शरणं व्रजे। शरणागतदीनार्त परित्राणपरायणां सर्वस्यार्तिहरां राम व्रतां त्वां शरणं व्रजे। सीतां विदेहतनयां रामस्य दयितां शुभां हनुमतां समाश्वस्तां भूमिजां शरणं व्रजे। अस्मिन् कलिमलाकीर्णे काले घोरभवार्णवे प्रपन्नानां गतिर्नास्ति श्रीमद्रामप्रियां विना। सर्वजीवशरण्ये श्री सीते वात्सल्यसागरे मातृमैथिलीसौलभ्ये रक्ष मां शरणागतं। कोटिकन्दर्पलावण्यां सौन्दर्यैकस्वरूपिणीं सर्वमङ्गलमाङ्गल्यां भूमिजां शरणं व्रजे।
शरणागतदीनार्त परित्राणपरायणां सर्वस्यार्तिहरां राम व्रतां त्वां शरणं व्रजे सीतां विदेहतनयां रामस्य दयितां शुभां हनुमतां समाश्वस्तां भूमिजां शरणं व्रजे अस्मिन् कलिमलाकीर्णे काले घोरभवार्णवे प्रपन्नानां गतिर्नास्ति श्रीमद्रामप्रियां विना सर्वजीवशरण्ये श्री सीते वात्सल्यसागरे मातृमैथिलीसौलभ्ये रक्ष मां शरणागतं कोटिकन्दर्पलावण्यां सौन्दर्यैकस्वरूपिणीं सर्वमङ्गलमाङ्गल्यां भूमिजां शरणं व्रजे शरणागतदीनार्त परित्राणपरायणां सर्वस्यार्तिहरां राम व्रतां त्वां शरणं व्रजे सीतां विदेहतनयां रामस्य दयितां शुभां हनुमतां समाश्वस्तां भूमिजां शरणं व्रजे अस्मिन् कलिमलाकीर्णे काले घोरभवार्णवे प्रपन्नानां गतिर्नास्ति श्रीमद्रामप्रियां विना सर्वजीवशरण्ये श्री सीते वात्सल्यसागरे मातृमैथिलीसौलभ्ये रक्ष मां शरणागतं कोटिकन्दर्पलावण्यां सौन्दर्यैकस्वरूपिणीं सर्वमङ्गलमाङ्गल्यां भूमिजां शरणं व्रजे शरणागतदीनार्त परित्राणपरायणां सर्वस्यार्तिहरां राम व्रतां त्वां शरणं व्रजे सीतां विदेहतनयां रामस्य दयितां शुभां हनुमतां समाश्वस्तां भूमिजां शरणं व्रजे अस्मिन् कलिमलाकीर्णे काले घोरभवार्णवे प्रपन्नानां गतिर्नास्ति श्रीमद्रामप्रियां विना सर्वजीवशरण्ये श्री सीते वात्सल्यसागरे मातृमैथिलीसौलभ्ये रक्ष मां शरणागतं कोटिकन्दर्पलावण्यां सौन्दर्यैकस्वरूपिणीं सर्वमङ्गलमाङ्गल्यां भूमिजां शरणं व्रजे शरणागतदीनार्त परित्राणपरायणां सर्वस्यार्तिहरां राम व्रतां त्वां शरणं व्रजे सीतां विदेहतनयां रामस्य दयितां शुभां हनुमतां समाश्वस्तां भूमिजां शरणं व्रजे अस्मिन् कलिमलाकीर्णे काले घोरभवार्णवे प्रपन्नानां गतिर्नास्ति श्रीमद्रामप्रियां विना सर्वजीवशरण्ये श्री सीते वात्सल्यसागरे मातृमैथिलीसौलभ्ये रक्ष मां शरणागतं कोटिकन्दर्पलावण्यां सौन्दर्यैकस्वरूपिणीं सर्वमङ्गलमाङ्गल्यां भूमिजां शरणं व्रजे शरणागतदीनार्त परित्राणपरायणां सर्वस्यार्तिहरां राम
व्रतां त्वां शरणं व्रजे सीतां विदेहतनयां रामस्य दयितां शुभां हनुमतां समाश्वस्तां भूमिजां शरणं व्रजे अस्मिन् कलिमलाकीर्णे काले घोरभवार्णवे प्रपन्नानां गतिर्नास्ति श्रीमद्रामप्रियां विना सर्वजीवशरण्ये श्री सीते वात्सल्यसागरे मातृमैथिलीसौलभ्ये रक्ष मां शरणागतं कोटिकन्दर्पलावण्यां सौन्दर्यैकस्वरूपिणीं सर्वमङ्गलमाङ्गल्यां भूमिजां शरणं व्रजे शरणागतदीनार्त परित्राणपरायणां सर्वस्यार्तिहरां राम व्रतां त्वां शरणं व्रजे सीतां विदेहतनयां रामस्य दयितां शुभां हनुमतां समाश्वस्तां भूमिजां शरणं व्रजे अस्मिन् कलिमलाकीर्णे काले घोरभवार्णवे प्रपन्नानां गतिर्नास्ति श्रीमद्रामप्रियां विना सर्वजीवशरण्ये श्री सीते वात्सल्यसागरे मातृमैथिलीसौलभ्ये रक्ष मां शरणागतं कोटिकन्दर्पलावण्यां सौन्दर्यैकस्वरूपिणीं सर्वमङ्गलमाङ्गल्यां भूमिजां शरणं व्रजे शरणागतदीनार्त परित्राणपरायणां सर्वस्यार्तिहरां राम व्रतां त्वां शरणं व्रजे सीतां विदेहतनयां रामस्य दयितां शुभां हनुमतां समाश्वस्तां भूमिजां शरणं व्रजे अस्मिन् कलिमलाकीर्णे काले घोरभवार्णवे प्रपन्नानां गतिर्नास्ति श्रीमद्रामप्रियां विना सर्वजीवशरण्ये श्री सीते वात्सल्यसागरे मातृमैथिलीसौलभ्ये रक्ष मां शरणागतं कोटिकन्दर्पलावण्यां सौन्दर्यैकस्वरूपिणीं सर्वमङ्गलमाङ्गल्यां भूमिजां शरणं व्रजे शरणागतदीनार्त परित्राणपरायणां सर्वस्यार्तिहरां राम व्रतां त्वां शरणं व्रजे सीतां विदेहतनयां रामस्य दयितां शुभां हनुमतां समाश्वस्तां भूमिजां शरणं व्रजे अस्मिन् कलिमलाकीर्णे काले घोरभवार्णवे प्रपन्नानां गतिर्नास्ति श्रीमद्रामप्रियां विना सर्वजीवशरण्ये श्री सीते वात्सल्यसागरे मातृमैथिलीसौलभ्ये रक्ष मां शरणागतं कोटिकन्दर्पलावण्यां सौन्दर्यैकस्वरूपिणीं सर्वमङ्गलमाङ्गल्यां भूमिजां शरणं व्रजे शरणागतदीनार्त परित्राणपरायणां सर्वस्यार्तिहरां राम व्रतां त्वां शरणं व्रजे सीतां विदेहतनयां रामस्य दयितां शुभां
हनुमतां समाश्वस्तां भूमिजां शरणं व्रजे। अस्मिन् कलिमलाकीर्णे काले घोरभवार्णवे प्रपन्नानां गतिर्नास्ति श्रीमद्रामप्रियां विना। इति श्रीजानकीस्तोत्रम् सम्पूर्णम्।